श्रीमत्परमहंसपरिव्राजकाचार्यवर्या पदवाक्यप्रमाणपारावारपारेण यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाध्यष्टाङ्गयोगानुष्ठान निष्ठा तपश्चक्रवर्ती अनाद्यविच्छिन्न श्री शङ्कराचार्य गुरु परम्परा प्राप्ता षड्दर्शन स्थापनाचार्या व्याख्यान सिंहासनाधीश्वरा सकल निगमागमसार हृदया साङ्ख्यत्रय प्रतिपादका वैदिक मार्ग प्रवर्तका सर्वतन्त्र स्वतन्त्रा आदिराजधानी विद्यानगर महाराजधानी कर्णाटक सिंहासन प्रतिष्ठापनाचार्या श्रीमद्राजाधिराजगुरु भूमण्डलाचार्या ऋष्यशृङ्गपुरवराधीश्वरा तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्करपादपद्माराधका श्रीमज्जगद्गुरु श्रीमदभिनव विद्यातीर्थ महास्वामि गुरुकरकमलसञ्जाता श्रीमज्जगद्गुरु श्रीभारतीतीर्थमहास्वामिनाम् तत्करकमलसञ्जाता श्रीमज्जगद्गुरु श्रीविधुशेखर भारती महास्वामिनाम् च चरणारविन्दयोः साष्टाङ्गप्रणामान् समर्पयामः।